आदिदेवं जगत् कारणं श्रीधरं लोकनाथं वेभुं व्यापकं शंकरं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याण पारायणं देवगो विप्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुंदरं सत्यनारायणं विष्णुमीशं भजे दक्षिणेयस्य गंगा शुभा शोभते राजते सारमायस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे संकटे संगरेयं जनः सर्वदा स्वात्मभिनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेद् यत् प्रसादाच्यतं सत्यनारायणं विष्णुमीशं भजे वांछितं दुर्लभं यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वंभरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणः साधुवैश्यश्च तुंगध्वजो ये भवन् विश्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन चा ब्रह्म बालत्रिणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्री दयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वंदितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदायस्त्रिसंध्यं पठे तस्य नश्यन्ति पापानि तेनाग्निना इंधनानि वशुष्काणि सर्वाणि वै